சீதாபதி ராம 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 ஃபோன் ஃபால்ட் ஆயிடுச்சு. அடிக்கடி 2 தடவை கட் பண்ணி போடுது. பபிவாஜோட கோவிந்தா கோவிந்தா ஜெய ஜானிகாந்த சுவாமி ஜெய ராம ராமா. நம்ம என்ன பண்ணுறது, ஃபோன் ஃபால்ட் ஆகுது. ராம தான் பகவான் தான் பார்த்துக்கணும். ராம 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 2 தடவை கட் பண்ணி போடுந்தாச்சு. பாதி ஃபஸ்ட்டு நம்ம மறுபடியும் முதலேருந்து படிக்க வேண்டியது. ராமா ராமா 69வது அத்தியாயம் பாராயணம் பண்ணோம். 68வது அத்தியாயத்தில் பாராயணம் பண்ணியிருக்கோம். 2 தடவை படித்து நிறுத்திட்டேன். ஃபுல்லாக படிச்சுக்கிட்டு வரும்போது ஃபோன் ஸ்டக் ஆயிடுச்சு. அந்த மறுபடியும் அதே அத்தியாயம் மறுபடியும் 2 தடவை அந்த அத்தியாயம் படிக்க வந்தார். ராமா ராமா ஸ்ரீமத் பாகவதே தசமஸ்கந்தே. எந்த அளவு தடங்கள் வந்து பாருங்க பாகவத பாராயணம் பண்ணும்போது. ஃபோன் சரியில்லை, நம்ம என்ன பண்ணுறது. ராம ஸ்ரீமத் பாகவதே தசமஸ்கந்தே அதே ஏகோன சப்ததிதம் அத்தியாய ஸ்ரீசுகோவாச்ச नरकं निहितं सुप्त्वा तदत्वाहं च योषितां कृष्णेन एकेन बह्वीनां तत्त्वक्षरार्धः चित्रं पदे दत्ते येकेनः वपुषः युगपत् पृथक् गृहेषु त्वयष्टसहस्रं स्त्रिय एक उदावहत् इत्युत्सुगद्वारवतीं देवर्षि दृष्टुमागमत् पुष्पितो भुवनरामत्वचालिकुल नादितां उत्पलन्तिवरां भोजं तह्लार कुमुदोत्पलैः चुरिदेश सरस्सूचैः भोजितां हंससारसैः प्रसादलक्षैः नवभिर्जुष्टं स्फाटिकराजते महामरकत प्रख्यैः स्वर्णरत्नपरिच्छदैः विभक्तिरत्यापद छत्परार्पणैः सलासभाभिः सुचिरां सुरालयैः संक्षिप्तमार्गाङ्कन वीदिदेहलिं पदोत्पदहात्पजबालिदादवां तस्यामन्दपुरं श्रीमदच्युतम सर्वदिष्णिभिः हरेः स्वकौशलं यत्र त्वष्ट्रा हास्यं दर्शितं तत्र षोडशभिः सत्मसहसैः श्रवणं कृतं विवेशैकतमं सौर्यः पत्नेन भवनमहत् विष्टप्तं पितृमस्तम्भै वैदुर्यफलगोत्तमैः इन्द्रनिलभैः कुट्यैर्जगत्या चाहतत्पुषाम् वेदननिर्मदिस्त्वष्ट्रा मुक्ताधाम विलम्बिभिः तान्तर आसनपर्यङ्कैः मन्योत्तम परिष्कृतिः दासिभिर्निष्कण्ठिभिः सुवासोभिरलङ्कृतं पम्पे कञ्जुकोष्णेश सुवस्त्रमणिकुण्डलैः रत्नप्रतिबन्धिनिगत्युतिभिर्निरस्त त्वान्तं विचित्र फलवेषु शिखण्डिनाङ्ग अत्यन्त यत्र विहिता गुरु धूपमक्षैर्निर्यान्तमीक्ष गणपुत्तय उन्नतः तस्मिन् समान गुणरूप वयस्सुवेश आसे सहर्ष यदया अनुसवं गृहिण्या विप्र तदर्श चमर व्यजनेन रुक्मदण्डेन सात्पदपदिं परिवेचयन्त्या तम स निरीक्ष भगवान सहसोत्थितः श्रीः पर्यङ्कतः सकलधर्मभृतां वरिष्ठः आनन्द्यपादयुगलं सरसा किरीटजुष्टेन साञ्चलिर् अविविशत् आसते आसनेस्वे तस्या वाणिज्यचरणं ततपः स्वमोत्न बिभ्रजगत् गुरुतरो अभि सदां पदिर्हि ब्रह्मनिदेव यत् गुणनाम युक्तं तस्यैव यच्चरणशौचम् आशेष तीर्थं सबुज देवऋषिवद्यं ऋषिः पुराणो नारायण नरसोः विधिनोदितेन पांजा विभाष्य मृदियामृतं निष्ठया तं प्राह प्रभ भगवते करमामहे किम् नारदोच नैवात्पदं तैव्यभः अखिललोकनाथे मैत्री जनेषु सकलेषु तमक्कलानां निश्चयसाय हि जगत्स्थितिरक्षणाभ्यां स्वैरावतार उल्काय वितामुत्सृष्ट दृष्टं तवाङ्गयुगलम् गणतापवर्गम ब्रह्मादिभिर्हदिः विचिन्त्य महादबोधिः संसारकोपपतितोत्तरणावलम्बं त्यायं चरम् अनुगृहान् यदा स्मृति स्यात् तदा अन्यदा विशत् गृहं कृष्णपत्न्या स नारदः योगेश्वरेश्वरस्याङ्ग योगमाया विवित्सया दिव्यान्तमक्षैस्तत्राभिः प्रिया चोत्तवेन च पूजितपरया भक्त्या प्रत्युत्थानासनादिभिः पृष्टच्च विदुषे वासु कदा आयातो भवानिधि क्रियते किं न पूर्णानाम् अपूर्ण अस्मदादिभिः अदा विब्रूहिणो ब्रह्मणे जन्मैदच्छोभणं गुरु सदो विस्मिता उत्थाय दोष्णिम् अन्यदगात् गृहं तत्रापि षष्ठ वयन्तं लालयन्तं सुतां शिशुन् अदो अन्यस्मिन् गृहे अपश्यन् मज्जनाय कृतोद्यमं जह्वन्तं च विधानाग्निन् यजन्तं पञ्चभिर्मगैः भोजयन्तं पितान् क्वाभिः पुञ्चानम् अवशेषितं क्वाभिः सन्त्याम् उपासीनं जपन्तं ब्रह्मवाक्यदम् एकत्र चासीत् चर्मभ्यां चरन्तम् आशिवत्मसु अश्वै गजैराधिक्वाभिः विचरन्तं कदाकृजं क्वचिच्चयानं पर्यङ्कस्तूयमानं च पन्थिभिः मन्त्रयन्तं च कस्मिंश्चिन् मन्त्रिभिश्च उत्तवादिभिः
जल क्रीडारथम क्वाभिः वारमुख्य बलाव्रतम पुत्रशत्रुमुख्यभ्यः तदं गाः स्वलंकृताः इतिहासपुराणानि शृण्वन्तं मङ्गलानि च हसन्तः हास्य कथया कदाचित् प्रियगृहे क्वापि धर्मं सेवमाणम् अर्थकामोच्च कुत्रचित् ध्यायन्ति मेघमासेन पुरुषं प्रकृते परमं शुश्रूषन्तं पूर्णं वाक्वाभिः वामिर्भोगैः सबर्यया कुर्वन्तं विक्रमं कैचित् सन्तिं चान्यत्र केशवं पुत्रापि सगरामेण चिन्तयन्तं सदां शिवं पुत्राणां दुहितॄणां च काले विद्युभयावनं दारिर्वयस्तत्सदृशैः कल्पयन्तं विभूतिभिः प्रस्तावनोमानयनैर् अवद्यानं महोत्सवान् वीक्षः योगेश्वरेशस्य तेषां लः विशिस्मृः गजन्तं सकलान् देवान् क्वापि प्रतिभिर्ऊर्जितैः पूर्तयन्तं क्वचित्तर्पं कोपारामडादिभिः चरन्तं मृत्युं क्वाभिः अयमारुह्य सैन्धवं ग्रन्थं तथा पशून् मैद्यान् फलितं यदुपुङ्गभिः अव्यक्तलिङ्गं प्रकृतिषु अन्धपुरगृहादिषु क्वचित् चरन्तं योगेषु तद्भावमुपत्सया अधोवाच ऋषिकेशं नारदः प्रहसन्निव योगमायोदयं वीक्षः मानुषीं ईयुषो गतिं विधाम योगः मायास्ते दुर्दशा अभिमायिनाम योगेश्वरात्मन् निर्बाधः भवत्पादनिषेवय अनुजानीहि मां देवः लोकंस्ते यशसा आप्लुतान् पर्यटाम्य तदोद्भवत्कायन् लीलां भुवनभाविनीं शिवहणोवाच ब्रह्मधर्मस्य वक्ताहं कर्तः तदनुमोदिता तच्चक्षुयां लोकम् इमम् आस्थितः पुत्रमागितः शिशुवाच इत्याचरन्तं सद्धर्मान् पावनाद्न् गृहमेदिनां तमेव सर्वगेहेषु सन्तमेकं ततः कृष्णस्य अनन्तविद्यास्य योगमाया महोदयं मुहुर्दृष्ट्वा ऋषिराभूत् स्फेतः जातकौतुकः इत्यर्थकामधर्मेषु कृष्णः श्रद्धितः आत्मना सम्यक् सभाजितः प्रीतस्तमेव अनुस्मरन् ययो एवं मनुष्यपदवीम् अनुवर्तमानो नारायण अखिलभवाय गृहीतशक्तिः रेमे अङ्गः षोडश सहस्रवराङ्गणानां सदृढ सौहृद निरीक्षणः हासजुष्टः यानिः विश्वप्रलयोद्भव वृत्तिहेतुः कर्माणि अनन्य विषयानि हरिश्चकार यस्तं गायति शृणुते अनुमोदते वः भक्तिर्भवति भगवती शववर्गमार्गे श्रीमद्भागवते महापुराणे पारमहंस संहितायां दशमस्कन्धे उत्तरार्थे कृष्णगार्हस्थ्य दर्शनं नाम एकोनसप्ततितमोऽध्यायः शरणं अभिवाजीवनस्मरण गोविन्द गोविन्द जय जानिकांत स्वामी जय राम राम की जय अद सप्ततितमोऽध्यायः श्रीशुकोवाच अदशस्य उपवृत्तायाम् कुक्कुडान् गोचतो अरसवन् गृहीतकण्ठ्य पदिभिर् माधव्यः प्रहातुरः वयं अरुर्वत्न् कृष्णं बोधयन्तेव वन्तिनः गायत् स्वलिषु अनित्राणि मंदार बणवायुभिः मुहूर्तं तं दैवीदीप्तिं नाम ऋष्यत् अधिशोभनं हरिरम्बण विश्लेषात् प्रियबाह्वन्तरं तद्गता ब्राह्मे मुहूर्त उत्तायः वाजुबस्पृश्य मातवः तत्यौ प्रसन्नकरणः आत्मानं तमसः परम एकं स्वज्योतिर् अनन्यमव्ययः स्वसंस्थया नित्यनिरस्तकल्मषं ब्रह्माख्यम् अस्योद्भव नाशहेतुभिः स्वशक्तिभिर्लक्षित भावनिर्विद्यम अतः अम्बस्य अमले यदा विधिः क्रियाकलापं परिधाय वाससि सकर सन्ध्योपकमादि सत्तमहो उदानुलो ब्रह्मजजाप वाक्यतः अवस्थाया अर्घमुत्यन्तं तर्पयित्वात्मनः कलह देवान् ऋषीन् पितॄन् वृत्तान् विप्रान् अप्यच्च चात्मवान् तेरणं रुक्मशृङ्गीनाम सात्वीनाम मौक्तिकसजाम पयस्विनीनां कृष्टीनां सवत्सानां सुवाससाम ददः रूप्यो गुराक्राणं सौमाजिनतिलैः सह अलङ्कृतेभ्य पिप्रेभ्य पद्मं दिने कोऽपि देववृत्तगुरुन् भूतानि सर्वसः नमस्कृत्य आत्मसम्बोधिर्मङ्गलानि समस्पृशत् आत्मानुभूषयामास नरलोक विभूषणं वासविभूषणैः स्वीयैः दिव्यशक्तिनुलेपनैः अवेक्ष्याज्यमं तदा आदर्शं गोवृषध्वजदेवतः कामस्य सर्ववर्णां पौरान्धपुरचारिणां प्रदाप्त प्रकृतिकामैः प्रदोष्यः प्रत्यनन्तद संविभज्याकृतो विप्रान् शक्ताम्बूल अनुलेपनैः सुहृदः प्रकृति दारानुवायुन्त तदा स्वयं तावत्सुद उपनीय चन्दनं परमात्मदं सुकृवत्यै
सुग्रीवाच्यर्हययुक्तम प्रणम्य आविस्थितो अकृतः गृहीत्वा सारथ्यस्थम् अतारुहत् सात्यकी उत्तम संयुक्तः पूर्वत्रामिव भास्करः ईक्षितो अन्तःपुरस्त्रीणां सव्रीड प्रेम वीक्षितः ऋषातिविशिष्टो निरगात् जातहासो हरण्मणः। सुधर्माख्यां सभां सर्वे वृष्णिभिः परिवारितः प्राविशत् यन्निविष्टाणमन्न सन्त्यङ्ग चतुर्मयः तत्र विष्ट परमासने विभुः अवो स्वभासा खगुपो अवपासयन् यदुत्तमः यदोडराजो विविधिः तारकागणैः मंत्रणा राजन् नाना हास्य रसै विभुम बहुदस्त्रनडाचर्य नर्तक्यस्ताण्डवः पृथक् मृदङ्गवेण मृजवेण ताल तरस्मनिः अनन्तरं जगद्दुष्टवश्चः सूलमाहतवन्तिनः तत्र ब्राह्मणः केचित् आसीनः ब्रह्मवादिनः पूर्वेषां पुण्यशसाम रक्तं चाकथयत् कदा अत्रैकपुरुषराजन् आहतो अपूर्वदर्शनः विज्ञापित भगवते प्रतिहारः प्रवेशितः स नमस्कृत्य कृष्णाय परेशाय कृताञ्जलिः राक्तम् आवेदयत् दुःखं जरासन्त निरोधजम् ये च दिग्विजये तस्य सन्नतिं ययुर्नृपाः प्रसख्यरुत्तस्तेन आसन्नयुधे ते गिरिव्रजे कृष्ण कृष्ण प्रमेय आत्मन प्रपन्न भयवर्जन वयं त्वां शरणं यामः भवभीतः पृथक्रियः लोकविकर्मणरतः कुशले प्रमत्तः कर्मं जयं तत्त्वदिदे त्वद्वदिदे भवदर्चने स्वे यस्तावतस्य बलवानिक जीविदाशम सत्य चिन्त्य अनिमिषाय नमोऽस्तु तस्मै लोकभवन् जगतिनः कलयावतीर्णः सत्रक्षणाय कलनिग्रहणाय चान्यः। कश्चित् तदीयम् अधियादिनिर्देशमीशकं किं वा जनः स्वकृतं मृच्छति तन्न विद्मः स्वप्नायुधं नृपसुखं परतन्त्रवेशः सत्सद्भवे भयेन मृतकेन दुरं वहामः यत्वा तदात्मनि सुगमं त्वदनीहलप्यं क्लिश्यामहे अधिकृपणास्तवमायुयेह तन्न भवन प्रणदसोग हराङ्घ्रि युग्मो बत्तन् वियुङ्क्ष्व मगधाह्वयं कर्मपाशात् यो भूभुजो आयुधमङ्गज वीर्यमेघो यत्र तुरोध भवने मृगराडिवाभिः यो वै त्वया वृण त्रीनवकृत्व उदात्त चक्रभक्तो मृदे खलु भवन्तम् अनन्तवीर्यं यत्त्वा नृलोकनिरतं सकृद्दूढदर्पो यस्मत् प्रजा रुजिनो अजित तत्विदेहि। दूतवाच यदि माहत संवृत्ता भवद्दर्शनकाङ्क्षिणः प्रपन्नः पादमूलं ते दीनानां समविधीयतां श्रीशुकोवाच राजदूते ब्रुवद्येवं देवर्षिः परमुत्युतिः विप्रत पिङ्गजडापरमं प्राद्रासित्य यदा रविः तां दृष्ट्वा भगवान् कृष्णः सर्वलोकेश्वरेश्वरः भवन्तमुत्थितः श्रीकृष्णः ससप्यः साणुको मुदा सभाजयित्वा विधिवत् तदा सनपरिग्रहम् अभाषे सुन्दरैर्वाक्यैः श्रद्धया तर्पयन् मुनिम् अविस्विदत्य लोहानं त्रयाणम् अहुदोपयम् अनुभूयान् भगवदलोहान पर्यटतो गुणः न हि दे अविदितं किञ्चित् लोकेश्वरकर्तृषु पादपृच्छामहे त्यश्वानं पाण्डवानां चिकीर्षितं। श्रीनारदोवाच दृष्टा मया दे बहुशो दुरात्ययः माया विभवस्वसुजश्च मायिनः भूदेश भूमश्चरदः स्वशक्तिभिर्भक्ष्णैरभिच्छन्न रुचो न मे अद्भुतं तपेक्षितं कर्कति साधुवेदितं स्वमाययेतमत् सुजदो नियच्छतः यत्विद्यमानात्मदयापपासते तस्मै नमस्ते स्वविलक्षणात्मने देवस्य य संसर्गः विमोक्षणं न जानतो अनत् महान् शरीरदः लीलावदार्हे स्वयस प्रदीपकं प्राज्वालयत्वा तमहं प्रपद्ये अदाप्य आशावये ब्रह्म नरलोक विडम्बनं राष्ट्रपैतृशसे यस्य भक्तस्य च विचिकीर्षितं रक्षित्वा महेन्द्रेण राजसूयेन पाण्डवः पारमेष्टकामं द्रुपदिस्तत् भवान् अनुमोदतां तस्मिन् देव कदवर्हे भवन्तः सुरादयः यदुक्षभः समेष्यन्ति राजानश्च यशस्विनः श्रवणात् कीर्तनात् ध्यानात् भूयन्ते अन्देवसायिनः तद ब्रह्ममयस्येवस किमुदेक्षा अविमर्शिनः यस्यामणं दिव्ययशः प्रदितं संसायं भौमो क्षतेः भुवनमङ्कल दिक्विदानां मन्दाकिनीति दिभिः भवदीति चादो गङ्गेति च चरणाम्बो पुणादिविश्वं श्रीशुकोवाच तत्र देश आत्मभक्षेषु आकृष्णत्सु विजिगीषया पाशपेशे स्मयन् नृत्यम् उत्तमं प्राह केशवः शिवगणवाच त्वं हि नः परमं चक्षुः सोऽनम् अन्ध्रात् तत्त्ववित् तदात्र
ब्रूहि अनुष्ठेयं शतत्वः कर्वाम तत् इत्युपामन्त्रितो व्रतः सर्वज्ञेनापि मुक्तवत् यदेशं सरस आदायः वत्तः प्रत्यभाषते श्रीहरे नमः शरण शरण गोविंद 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 अदि एक सप्ततितमोऽध्यायः शिशुकोवाच युधिर्दम् आगण्यः देवर्षि उत्तव अब्रवीत् सप्तानम मदमाख्यायः कृष्णस्य च मदामदिः महामदिः उतुवाच यदुक्तं ऋषिणा देव साचिव्यं यक्षदस्तयः कार्यं पैतृशस्य रक्षश्च शरणेशिनां यष्टव्यं राजसूयनः चक्रधयिना विवो अदो जरासुतजय वयात्वम् अदो ममः अस्माकं च महानतः ह्येदेनैव भविष्यति यतश्च तव गोविन्दराज्ञबद्धं विमुञ्चतः सवै दुर्विषहो राजः नाहायद समो बले बलिनामपि साञ्जेषं भीमं समबलमबला तैरद सदुदेव्य जयतव्यः मा सदा अक्षिहिनीयुधः ब्रह्मण्याप्यतितो विप्रेण प्रत्याख्यादिगर्हिचित् ब्रह्मवेषधरो कत्पथं भिक्षेते वृगोदरः हनिष्यति न सन्देहो त्वैरते तव सन्निधं निमित्तं परमेशस्य विश्वसर्गनिरोधयोः हिरण्यगर्भ सर्वस्य कालस्य अरूपिणस्तव आयन्ते ते विशदकर्म हेष्यतेभ्य राष्ट्रं स्वशत्रुवदम् आत्मविमोक्षणं च वाप्यस्य कुञ्जरपतिर्जनकात्मजाय यत्र च शरणमुनयो वयं च विरासन्तबल कृष्णः सूर्यात्ताय उपकल्पते प्राय भागविपाकेन तव चापि मदः क्रतुः शिशुवाच यद्वचो राजन् सर्वतोपुत्रमच्युतम् देवर्षि यदुवृत्तश्च कृष्णश्च प्रत्यभोजयन् अदादिशत् प्रयाणाय भगवान् देवकीसुतः नृत्यान् दारुकजैत्रादीन् अनुत्याप्य कुरन् विवह निर्गमय्य अवरोधान् स्वान् स्वसुतान् सबले छदन् सङ्कर्षण अनुत्याप्य यदुराजं च शत्रुहन् सोदवनीतम स्वरदम् आरुहत् गरुडध्वजं तदुरतत्व फड साधिनायकैः करालया परिवृत आत्मसेनया मृदङ्गव्यजानक सङ्गगोमुखैः प्रघोषघोषित खगुवो निराक्रमत् नृवाजिकाञ्चनं शिबिकाभिरच्युतं सहात्मजापतिमग्नं सुव्रतायुः वराम्बराभरण विलेपणस्रजः सुसम्वृतो दिविराशि चर्म पाणिभिः अरोष्टुगो महिष खदास्पदरिणः करुणिभिः परिजनवारयोषितः स्वलं कृतः कडकुडिकम्बलाम्बरात् व्यवस्करः आदियुज्यं सर्वतः बलं बृहत् त्वजपड छत्रचामरे वरायुधावरणकिरीटवर्मभिः दिवांशुभिस्तु तुमुलरवम् अभोरवे यदार्णवः शुभिदतिमिङ्गलोर्भिः अदो मुनिर्यदुपतिनः सभाजितः प्रणन्द्यतं हृदि विदधत् विहाय सा यशं व्यतत् व्यवसितम् आहृतार्हणो महन्त सन्दर्शन निवृतेन्द्रियः राजतोदमुवाचेतु भगवान् प्रीणयन् गिरा मा वेष्टतोदपत्रं बहु गादयिष्यामि मा कथम् इत्युक्तः परिस्थितौ दोदः यदावत् अवदन्तुमान् देभिः सन्दर्शनं सौर्यः प्रत्यक्षन् यन्मुमुक्षवः आनत्वा सौवीरं मलं स्थित्वा गणेशनं हरिः गिरिन् अधिराधियायः पुरक्रामवृचाकरान् तदत्रिषत्पदिमग्यदत्वा मुकुन्ताद सरस्वतीं पञ्चालानद मत्स्यांश्च सक्रपस्थम् अदागमत् तम् उवाहतमागत्य प्रीतः दुर्दर्शनमुद्रणम् अचरसत्त्वनिरगात् स्वोपाध्याय सुहृत्प्रदः गीतवादित्र घोषेण ब्रह्मघोषेण पूयस अप्यजातः स ऋषिकेशं प्राणं विपात्रतः दृष्ट्वा विक्रीन्न हृदयः कृष्णं स्नेहेन पाण्डवः विचरात् दृष्टं प्रियतमं सस्वजाद पुनः द्वैप्यं परिष्वज्य रमामलालयं मुकुन्दगात्रं द्रौपदीर्हदाशुभः देवे परं निर्वृतिम् अश्रुलोचन ऋष्य धनुर्स्मृतलोकविक्रमः तं माधुरेयं परिरप्य निर्वृतः भीम स्मयन् प्रेम जवाकुलेन्द्रियः यमो किरीटे च सुहृत्तममुदः प्रवृत्तबाष्पः परिरेभिरे अच्युतम् अर्जुनेन परिष्वक्तो यमाप्यम् अभिवादितः ब्राह्मणेभ्यो नमस्कृत्य प्रत्यभ्यश्च यथार्थतः मानितः माणिक्यामासु पुरुषञ्च कैकेयान् सूदमाहतगन्धर्वा वन्दिनश्चोपमन्त्रिणः हृदङ्गसङ्गपडः वीणापणवगोमुखैः ब्राह्मणश्च अरविन्दाक्षं दुष्टनन्द्रुतजगुः एवं सहृदय पर्यस्तः पुण्यश्लोकः शिखामणिः संस्तूयमाण भगवान् विवेशालङ्कृतं पुरं संसिक्तपद्मकर्णं मदगन्तं द्वये चित्रध्वजः कनकतोरण
पूर्णकुम्भे दृष्टात्मभिर् नवदुकूल विभूषणाश्रक्य गन्धर्द्रभिर्युवतिभिश्च विराजमानम् उत्तिप्त दीपबलिभिः कदिसत्मजालं विद्याधूपरुचिरं वरसत्पदाकं मुत्तन्हेमकलसिः रजतोरुशृङ्गैर्दष्टं तदर्शपवणैः कुलराजतामः प्राप्तं निसंज नरलोचन बाणपात्रम् औत्सुक्यं विस्लदित केश दुकूलवन्तः सत्यसज्जगृहकर्म पदिंशतल्पे दष्टं युवतयः स्म नरेन्द्रमार्गे तस्मिन् सुसङ्कुल इवास्वरत त्रिपद्भिः कृष्णं सभाज्यम् उपलभ्य घातिरूढाः नाजोभिखिर्य पशुभिर्मनसोपगुह्य स्वस्वागतं विदुर्वोत्स्मय वीक्षितेन वोचस्त्रियः पदिः निरीक्ष्य मुकुन्दपत्निस्तारा यदोडभः सः किमाहार्यं भूमिः यच्चक्षुषां पुरुषमौलिर्उदारहास लीलावलोक कलयोत्सवमादनोति तत्त्वोपसंगम्य पौरामङ्गलपाणयः चक्रुः सवर्यं कृष्णाय श्रेणिमुख्या हदेन सह अन्धपरजनैः प्रीत्या मुखन्तः पुल्ललोचनैः स सम्भ्रमिराप्यभेदः प्राविशत् राजमन्दिरं पृदा प्रार्थयन् कृष्णं त्रिकोणेश्वरं प्रीदात्म उत्थाय पर्यङ्कात् सश्वशा परिशस्वजः गोविन्दं गृहमाणीय देवदेवेशमातृतः पूजायं नाविदत् कृत्यं प्रमोदोपहदो शुभः पितृससुर् गुरुस्त्रीणां कृष्णश्चक्रे अभिवादनं स्वयं च कृष्णय राजन भगिन्या चापि वन्तितः शश्वः सञ्चोदिता कृष्णपत्न्यश्च सर्वसः आनश्च रुक्मिणीं सत्यं पत्रं चाम्बवतीं तदा काळीन्द्रमित्रविन्दं च सैप्यं दाक्टजिदिं सदिम् अन्यश्चाप्यागता यास्तु वासश्चन्द्र मण्डनादिभिः सुखं निवासयामास धर्मराज जनार्दनः ससैन्यं साणुकामात्यं सभाज्यं च नवं तर्पयित्वा काण्डपेन भक्ष्णीं पाल्गुणसंयुधः मोचयित्वा मयं जेन राक्षः दिव्या सभा तदा उपासकदिशन्मासन राक्षः प्रियचिकित्सया विहरन् अलमारुह्य पाल्गुणेन बडैर्द्रुतः श्री हरेण शर्म गोपिकाजनस्म गोविन्द गोविन्द आदित्य सप्तमोऽध्यायः श्रीशुकोवाच एकदा सभामध्ये आश्रितो मुनिपर्वतः ब्राह्मणः सत्यवैश्यर् भ्रातृभ्यश्च युधिष्ठिरः आचार्यकुलवृत्तश्च ज्ञातिसम्पन्तिबान्धवैः शृण्वतां एव चैतेषाम् आभाषेदुमुवाचः युधिष्ठिरो उवाच तद्राजन् गोविन्दराजसूयन पावनिः यक्षः विभूतिर्भवतस्तत् सम्पादय नः प्रभो पद्पादके अविरतम पर्ये चरन्ति ध्यायन्त पत्रनशने स्वजगो गृह्णन्ति विन्तन्ति ते कमलनाभ बभावर्गम् आशासदे यदि आशिष ईशनान्ये तद्देव देव पवद चरणारविन्द सेवानभावमिह पश्यतु लोक एषः यत्त्वं भजन्ति न भजन्त्युत वो वै येषां नष्टं प्रदर्शय विभुः कुरु सञ्चयानं न ब्राह्मण स्वपरभेदम् अधिस्तव स्यात् सर्वात्मनः समत्रशे स्वसुखानुभूतेः संसेवतां सुरतरोदिवदे प्रसाद सेवानुरूपमुतयो न विवर्जयो अत्र शिवहणोच सम्यक् व्यवसितं राजन् भवदा शत्रुकर्षण कल्याणि देन दे कीर्तिर्लोहाननु भविष्यति स्त्रीषीणां पितृदेवानां सुहृतामपि न प्रभुः सर्वेषामपि भूतानमेप्सितः कुदराडयत् विजित्यं त्रिपदीं सर्वान् कृत्वा च जगतिं दशः सम्भूत्य सर्वसंभारान् आहृष्ट महाकृतम् एदेते भ्रातरं राजन् लोहपालम् अंशसम्भवाः चिद अस्मि आत्मवदा देहं तुजयो यो अकथात्मभिः न कश्चिन् मत्परं लोके तेजसः यशसा विभूतिभिर्भवेत् देव हविः किमु पार्थिवः शेषोवाच निशम्य भगवद्गीतमप्रीतः पुल्लमुखाम्बुजः प्रातुं दिग्वजये आयुक्त विष्णुतेजो उपब्रह्मिदान् सखदेवं दक्षिणस्यामादिशद् सह सुञ्चयः दिशि प्रदिश्यां नकुलम् उदीच्यां सव्यसाचिनं प्राच्यां गृहोदरं मत्स्यः कैकैः सगपत्रगैः मत्रगैः देवजित्य प्रभान् विरह आजक्षो दिव्य ओजसा आजल सत्रे बोधे द्रविणन्द्रवदक्षिधे श्रुत्वाजितं जरासन्दं द्रुपदेर्ध्यायदो हरिः अहो वायं तमेव अत्य उत्तमः यमुवाच भीमसेनार्जुनः कृष्णो ब्रह्मलिङ्गतराश्रयः जगपद्गिरिव्रजं दातः बृहत्तरसुतो यतः
देहगत्वः आदित्यबालां गृहेषु गृहमेदिनं ब्रह्मण्यं समयाचरन् राजन्यः ब्रह्मलिङ्गिनः राजन् वित्य अदितीन् प्राप्तान् अर्थिन् दूरमागतान् तन्न प्रयच्छ पत्रं ते यद्वयं कामयामहे किं धर्मश्चं तितिक्षणं किम् आहार्यम् आसादुभिः किं न देयं वदान्यानां कः परः समदर्शिनां यो अनित्यनः शरीरः सदं ज्ञेयं यशो ध्रुवं नाचिनोति स्वयं कल्पः सवाच्यः स्वच्चैव सः हरिश्चन्द्ररन्दिदेव उञ्जवृत्तिः शिविर्बलिः व्याधकबोध बहवः शत्रुवेन ध्रुवं गदाः शिशुवाच स्वैराकृति आकृतिव्यस्तांस्तु शरीराकृतिव्यस्तांस्तु प्रकोष्ठे जाहतेन्द्र अभिः राजन्यबन्धं व्यक्तः दृष्टपूर्वान् अचिन्तयत् राजन्यबन्धवः ह्येते ब्रह्मलिङ्गानि विप्रति कदापि विक्षितं तेभ्यः आत्मानमपि दुस्त्यजं बलेर्नु श्रूयते कीर्तिर्वितता दिक्ष्वकल्मषाः ऐश्वर्यात् प्रंसितस्यापि विप्रव्याजन्य विष्णुनः स्वयं जिहिषदेन्द्रस्य यष्टमेत्यजुरूपिणे जानन्नपि मह्यं प्रादत्त वाद्यमानोऽपि दैत्यराट् जीवदा ब्राह्मणार्थाय फोन्वर्तः शत्रबन्धन देहेन पदमानेन नेहदा विपुलं यशः इत्युदारमधिः प्राह कृष्णार्जुन बृहोदरान् हे विप्रवीर्यतां कामः ददामि आत्मनिशिरो अभिपः शिवहोवाच युक्तं न देहि राजन्त त्वन्तोषो यदि मञ्जसे युक्तातिनो वयं प्राप्त राजन्या नान्नकाङ्क्षिणः असौ वृकोदरः पार्थस्तस्य प्रादार्जुनो ह्ययम् अणियर्मादृयं मां कृष्णं जानीहि ते रूपम् एवम् आवेदितो राजः जहास्वच्छैः स्ममागतः आह चामश्रुतवन्तः युक्तं दर्हि तदामिवः तत्पयः वीर्णाभ्यच्छे यदि विक्लवच्छेदसा पदरं स्वबलिं त्यक्तः समर्थं शरणं गतः अयं तु वयसा तुल्यः नादिसत्त्वो न मे समः अर्जुन न भवेत् योक्ता भीमस्तुल्यबलो ममः इत्युक्तः भीमसेनायः प्रादायः महतीं गदां यदि यम स्वयमादायः जखाम पुरात् बहिः तदा समय कले वीरौ संयुक्ता विदरेतरौ जगत्सुन्दरवज्रकल्पाप्यम गताप्यम रणौ दुर्मदौ मण्डलानि विचित्राणि सव्यं दक्षिणमेव च चरदशुभे युक्तमनडयोरिव रङ्गिनोः तदच्छटा सप्त भजनिष्पेषसन्निभः कतिको क्षिप्तयो राजन तन्तयोरिव तन्तिनोः देवे गदहे भुजजपेन निपात्यमाने अन्यन्युतः अंसकडिपाद करोरुजतृन् स्वर्ण बभूवधुर्विभेद्य यथार्कशाखे संयुत्यदुर्तिरतयोरिव दीप्तमञ्जवोः एतयोः प्रहदयोर्कदयोर्वीरौ कृत्वा स्वमुष्टिभिरय स्पर्शैरर्भिष्टां पुष्टां स्पर्शैरम्बिष्टां सप्तस्तयोः कृत्वा स्वमुष्टिभिरयः स्वशैरम्बिष्टां सप्तस्तयोः प्रहृदोरिवयोरिवासि निर्गादवत्स परुषस्तलदाडनोत्तः वयोर्यवं प्रहृदः समशिक्षा बलोजसोः निर्विशेषम् अभूत् यत्तम् अक्षिण जवयोन्नृप एवं द्वयोर्महारथः इत्यतः सप्तविंशतिः दिनानि रगं सत्र सुहृत्पन्निशि तिष्ठतः एकतमात्रयं बहिः प्राह राजन् मृगोदरः न शक्ताहं धरासन्तं दुर्जेतमिति पातव सत्त्वजन्ममृतिं वेत्पान जीवितं च चराकृतं पार्थम् आप्याययन् स्वेन तेजसा चिन्तयत् हरिः सञ्चिन्त्य हरिवदोपायं भीमस्य अमोघदर्शनः हर्षयामास बिडपं पाडयन्निव संज्ञया तद्विज्ञाय महासत्त्वभीमः प्रहृतं परः बृहित्वा पादयो शत्रुं पादयामास भूतले एकं पादं पदाक्रम्य दोर्भ्याम् अन्यं प्रगृह्य सः उदतपाडयामास साहामिव महारजः एकपादोर्वृषण कडिपृष्ठस्तनांसके एकवाक्पक्षी भ्रूकर्णे सकले तत्रसुप्रजः आह गौरमहान् आसीत् निगदे मगधेश्वरे पूजयामास दुर्भेमं परिरप्य जयाच्युतं
सगदेवं तत्तनयम भगवान् अद्भुतपावनः अप्य चिन्तत् अमे आत्मा महदानम पतिं प्रभुः मोचयामास राजन्यान् समृद्धः मागधेन ये श्रीहरे नमः शं शं गोविंद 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 अदत्रे सौदेदमध्यायः श्रीसुवाच ऐदत्रे सदान्यष्टविदलयः यदि निर्जतः दे निर्गतः गिरित्रण्यं मलवाससः सूक्ष्मवदनः संरोध परिकर्षितः दुत्तस्ते कणश्यामं पीतगौसेयवाससं श्रीवत्साङ्गं सदृभासं पद्मकर्पारुणेक्षणं चारुप्रसन्नवदनं स्फुरन् मकरकुण्डलमच्च पद्महस्तं पदाशङ्करदाङ्कैः उपलक्षितं किरीटहार खड्गखडिसूत्राङ्कदाच्छिदं राजत्परमणिग्रीवं निवेदमणमालयः पिबन्तैव चक्षुत्वं लिखन्तैव च जिह्वया चिक्रन्तैव नासाब्जं रम्भन्तैव बाहुभिः प्रणेमुर् हदपाप्मानो मूर्तभिः पादयोर्हरेः कृष्णसन्तस्नाह्लादत्वस्तसंरोधनक्लमाः रससंसर श्रीकेशं गिर्भिः प्राञ्जलयो नृपाः राजनौचुः नमस्ते देवदेवश प्रबन्नात्यहराव्ययः हरव्यय प्रबन्नान् वाहिन कृष्णः निर्विन्नान् घोरसंसदेः नैनं नादान् असूयामः माकदम मधुसूदन अनुग्रहो यत् भवतः रक्तं राज्यच्युतिर्विभोः राजेश्वर्य मदन्नतः नशयो विद्यते नृपः तन्माया मोहितो अनित्यः मन्यते सम्पदचलः युगदृष्टाम यदा बालः मन्यन्त उदकाशयम् एवं वैकारिकम् मायम् आयुक्तः वस्तु चक्षते वयं पुरा श्रीमदनष्टदृष्टयो जिगीषयास्यां इदरे तरस्पृतः तन्त्र प्रजास्पः अधिनिर्गुणो अधिनुक्तना प्रभुः मृत्युं पुरस्त्वौ अभिगणय्य दुर्मदः दयेव कृष्णात्य गभीरं हस तुरन्तवीर्येण विचालितः श्रियः कालेन मदन्वा भवदानुकम्पया विनस्तदर्भाश्चरणौ स्मरामदे अदनुराज्यं जगदष्टरूपितं देहेन सस्पत्य पदतरुचं भुव उपासितव्यं स्पृहयामहे विभो क्रियाबलं प्रत्यच कर्णरोचनं तन समाधि तं नः समाधिशो उपायं येन दे शरणाब्जयोः श्रुतिर्गता न विरमेदपि संसृतामिह कृष्णाय वासुदेवाय हरये परमात्मने तं नः समाधिशोपायं येन दे शरणाब्जयोः श्रुतिर्गता न विरमेदपि संसृतामिह कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः शिशुवाच संस्तूयमानो भगवान् राजभिर्मुक्तबन्धनैः प्राणः कर्णस्तादः शरण्य शक्षया गिरा शिवखण्वाच अत्यप्रपदेव भुवः मयि आत्मन्याखिलेश्वरे सुदृढः जायते भक्तिर्बाणम् आशंसितं तथा दृष्ट्या व्यवसितं भुवः भवन्तर्दभाषिणः श्रेयस्पर्य मदन्नाहं पश्य उन्मादकं तृणाम ऐहेय अवशोभेनः रावणनरको अवरेः श्रीमदात्मप्रंसिता स्थानात् देवदैत्य नरेश्वरः भवन्त यदभिक्षाः देहात् उत्पाद्य मन्दवत् मायन्तो आत्मनिर्वक्तः प्रजाधर्मेण रक्षत सन्तन्वन्तः प्रजातन्तून् सुखं दुःखं भवापवो प्राप्तं च सेवन्तो मच्युत विचरिष्यत उदासीनश्च देहादौ आत्मनाम कृतव्रतः मय्यावेश्य मनः संयोग मामन्ते ब्रह्म यास्यत शिशुवाच इत्यादिष्ट नृपान् कृष्ण भगवान् भुवनेश्वरः तेषां नियुक्तभूषपुरुषांस्तुयो मज्जनकर्मणि सपर्यकारयामास सगतेवेन भारत नरदेवोच्चितैर्वस्त्रैः भूषणैः शक्तिलेपनैः वदयित्वा वरानः स्नातान् समलङ्कृतान् लोकश्च वेदैर्भुक्तं ताम्बूल आद्यैर्दुभोषितैः ते भोजिता मुखन्तेन राजानं मृष्टकुण्डलाः विरजुर्मोचितः श्लेषात् प्रारुडन्त यदाग्रहः तदान् सदास्मान् आरोप्यः मणिकाञ्चनभूषितान् प्रणयः सुन्दरैर्वाक्यैः स्वदेशं प्रत्ययापयत् एवं मोचितः कृष्णेन सुमहात्मना वयोस्तमेव जायन्तः कृतानिच्च जगत्पतेः जगतुः प्रकृतिभ्यस्ते महापुरुषचेष्टितं यदान् वसासत् अहमस्तथा सकुर् जरासन्तं खादयित्वा भीमसेनेन केशवः पार्थप्यं संयत प्रातत् सगदेवेन पूजितः तत्पदे गाण्डवप्रस्थं सङ्गान् तत्पुर्जिदारयः हर्षयन्तः सुसुहृदुर्हृदं चासुगावहः तत्सत्त्वपीडमनसः इन्द्रप्रस्थ निवासिनः प्रेडिरेस्मागतं शान्तं राजा चाप्तं मनोरथः अभिवन्त्यादराजनं भीमार्जुन जनार्दनाः सर्वम् आश्रवयान् चक्रु आत्मना यदनिष्ठितं निशम्य धर्मराजस्तत्तु केशवेन अनुगम्बितम् आनन्द
आनंदाश्रुकणं मुञ्चन ब्रह्मण नवाच किंचन श्री हरे नमः शरण गोविंद गोविंद। अथ चतुस्सप्ततितमोऽध्यायः। श्रीशुकोवाच एवं युधिष्ठिरराजः जरासन्धवधं श्रीशुकोवाच एवं युधिष्ठिरराजः जरासन्धवधं विभुः कृष्णस्य चाणभावं तं श्रुत्वा प्रीतिस्तमब्रवीत्। युधिष्ठिरोवाच श्रीशुकोवाच एवं युधिष्ठिरराजः जरासन्धवधं विभोः कृष्णस्य चाणभावं तं श्रुत्वा प्रीतिस्तम् अब्रवीत्। युधिष्ठिरोवाच यस्यैलोक्य गुरवः सर्वे लोकमहेश्वरः पठन्ति दुर्लभं कृत्वा सरसेवानुशासनं स भवन अरविन्दाक्षो दीनानाम येषमाणिनं सत्यानुशासनं भूमस्य ददत्यन्त विडम्बनं न ह्यकस्य आत्मीति यस्य ब्रह्मण परमात्मनः कल्पविर्वर्तते द्वेजः रसते च यदा रवेः अवेदे अजित भक्तानां ममाहमिति माधव त्वं दवेदिच्छ नानादिः पशूनामिव वैकुण्ठा। शेषुवाच यज्ञे काले अव्रयुक्तान् सर्वत्वजः कृष्णान् मोदितः पार्थो ब्राह्मणान् ब्रह्मवादिनः अयिवायुनो भरद्वाजः सुमन्त्र गौतमो असितः वसिष्ठश्रवणः कल्पो मैत्रेयः कवशस्त्रिदः विश्वामित्र वामदेवः सुमतिर्जैमिनिकृतः पैल पराशुरो गर्गो वैशम्पायनो एव च अदर्व कश्यपो दौर्भ्यो राम भार्गव आसुरिः वेदिहोत्र मदच्छन्द वीरसेनो अकृतमृणः उभुहतस्तथा जाह्नवीः द्रोणभीष्म कृपादयः धृतराष्ट्रः सकसुतः विदुरश्च महामतिः ब्राह्मण क्षत्रिय वैश्य शूद्र यक्षतितृक्षवः अत्रयोः सर्वराजानः राज्ञं प्रकृतयो नृपः हस्ते देवयचनं ब्राह्मणः स्वर्णलाङ्गलैः पृष्ट्वा तत्र यदां नायं दीक्षयान् चक्रिरे नृपं हैमा किलोपकर्ण वर्णस्य यदा पुरः इन्द्रादिको लोहपाल विरिञ्चभव संयुधाः सकणः सिद्धगन्धर्व विद्याधरमहोरकः मुनिगे यक्षरक्षंसि खगकिन्नरचारणः आचानश्च समाहूत राजपत्न्यश्च सर्वशः राजसूयं समीयस्म राज्ञः पाण्डुसुतस्य वै ज्ञानीरकृष्णभक्तस्य शुभवर्णम् अभिस्मिताः अयाजयेन महाराजं राजः देववत्सः राजसूयेन विधिवत् प्राचेदसं युवामरः सौत्यः अहन्यवणिबालो राजगान सदसस्पतिन् अवोजयेन महाबाहन यदावत् सुसमाहितः सदस्य आक्रियार्हणार्हं वै विमृशन्त सभासदः आत्य गच्छन् अनेकान्त्यात् सखदेवस्तदा ब्रवीत् अर्हदिह्यच्युत षष्ठ्यं भगवान् सत्पदं पदिः एष वै देवता सर्वः देशकाल धनादयः यदात्मकम् इदं विश्वं प्रदवश्च यदात्मकः अक्षराहुतयो मन्त्रः सांख्यं योगश्च यत्परः एक एवात्विदयो असौ अदित आत्म्यमिदं जगत् आत्मनात्माशयः सप्तः सुजत्यापति हन्ति च विविधानेक कर्माणि जनयन् यदवेक्षयाम् ईहते यदीयं सर्वशैव धर्मादिलक्षणम् अस्मात् कृष्णाय महते विधीयतम परमार्हणम् एवं चेत् सर्वबोधानाम् आत्मनश्चार्हणं भवेत्। सर्वबोधात्मबोधः कृष्णाय अनन्त्यदर्शने येयं शान्ताय बोधायः तत्तस्य अनन्त्यमिच्छदा एतत् सगतेव अभूत् दृष्टिं कृष्णानुभाववित् तच्छ्रुत्वा दृष्टौ सर्वे साधुः सात्विकी सत्तमाः श्रुत्वा त्रिजयरिदं राजा ज्ञात्वा हार्तं सभासदां समर्हयते ऋषिकेशं प्रीतः प्रणयविह्वलः तत्पादौ अवनिज्यावः सरसा लोहपावनिः सभार्यसाणुधामात्यः सकुटुम्ब अवहन्मुता वासभिः पीतकौशेयर्भूषणैश्च महादनैः अर्ह्यद्वासुपूर्णक्षो नाशगत् समवेक्षितम् एतं सभाजितं वीक्ष्य सर्वे प्राञ्जलयो जनः अमोधयेदि नैमस्तं निवेदः पुष्पवृष्ट्यः इत्थं निशम्य तमघोषसुध स्वपीडात् उत्थाय कृष्णगुणवर्णन अजातमञ्जुः अक्षिप्य बाहमिदमाह सदस्यमर्षि संश्रावयन् भगवते परुषाण्यभीतः एषो ददते कालयिधिः सत्यवदे सुधिः वृत्तानामपि यत् वृत्तिर्बालवाक्यैर्विभिद्यते वीयं पात्रविदां श्रेष्ठा मा बन्त्वं बालभाषितं सदसस्पदयः सर्वे कृष्णो यत् समुदार्हणे अभविद्याव्रतधरण ज्ञानवित्तश्च कल्मषान् परमर्षिन् ब्रह्मरिष्ठान् लोहपालश्च भोजितान् सदसपदीन् अधिक्रम्य गोबालः कुलवंशः यदा काक पुरोडासं सपद्यं कथमर्हति कर्णाश्रमकुलाभेदः सर्वधर्म बहिष्कृतः स्वैरवत्ति गुणैर्हीनः सपद्यं कथमर्हति यदिनैषदा हि कुलं शब्दं सद्बहिष्कृतं वृदाबाणरदं ससत् सपद्यं कथमर्हति ब्रह्मस्य सेवितां देशान् हित्वैते अब्रह्मवर्चसं समत्रं दुःखमाश्रित्य वादन्ते तस्य प्रजाः
एवमादिन्यपत्राणि बभाषे नष्टमङ्गलः नोवाच किञ्चित् भगवान् यदा सिंहः शिवारुदम् भगवन्यन्तरं श्रुत्वा दुःसहं तत् सभावसतः कर्णोपिदाय निर्जग्मुः सबन्तश्चेदीपं वृषा निन्ताम भगवतः शृण्वस्य तत्परस्य जनस्य वा अदो नावेदि यः स्वाभियात्यतः सुकृताच्युतः अदो पाण्डुसुधाकृतः मत्स्यकैकेयसञ्चयः उदा यदा समस्तस्तुः शिशुबालजिकांसवः ततश्चैत्यस्तु असम्प्रान्तो चक्रुहे गर्कचर्मणि वर्षज्ञान कृष्णपक्षीयान राक्षस सतसि भारत दावदत्ताय भगवान् स्वान् निर्मार्य स्वयं वृषा शिलासुरान्तचक्रेणः दहरावदतो इन्द्रवोः शब्दकोलाहलो अप्यासित् शिशुबाले हदे महान् अशानुयायिनः उभोपा दत्रुवज्जीवितैषिणः चैत्यदेहोत्थितं ज्योतिर्वासुदेवम् उपाविशत् पश्यतां सर्वभूतानां उल्केव भुवि काच्युता जन्मत्रयानुगुणितं वैरसंसप्तया धिया त्यायं स्तन्मयदाम यादव भावहि भवकरणं ऋत्विक्भ्यः स सदस्येभ्यो दक्षिणं विपुलामतात् सर्वं सम्भोज्य विधिवत् चक्रे अवभृतं एकराट् साधयित्वकृतं रक्तः कृष्णयोगेश्वरेश्वरः उपासकदिशन् मासान् सौरभिरभियाचितः ततो अनुज्ञाप्य राजानम् अनिच्छन्तम् अभीश्वरः अयो सभार्य सामर्थ्यः स्वपुरं देवैकसदः परिणतं तत्त्ववाक्यान् मया ते बहुविस्तरं वैकुण्ठवासिनो जन्मः प्रशापात् पुनः पुनः राजसूयौ अपृत्येन स्नादो राजः युधिष्ठिरः ब्रह्मक्षत्रसभामध्ये शुचिवे सुरराडिव राज्ञः सभाजिता सर्वे सुरमाणव केचरः कृष्णं श्रोतुं च संसन्तः स्वधामानि ययुर्मुता दुर्योधनं मृते पापं कलिं गुरुकुलामयं योनसेः श्रियं स्वेदं दृष्ट्वा पाण्डुसुतस्य दां यदम कीर्तयेत् विष्णुः कर्म चैत्य वदादिगं राजमोक्षं विधानं च सर्वपापैः प्रमुच्यते इति श्रीमद्भागवते महापुराणे दशमस्कन्धे उत्तरार्धे शिशुपालवधो नाम चतुस्सप्ततितमोऽध्यायः। श्रीहरे नमः। शर्मः गोविन्द गोविन्द। जय जानकीकान्त स्मरण जय जय राम राम। अध पंचसप्ततितमोऽध्यायः। श्रीराजोवाच राजा शत्रुस्तं दृष्ट्वा राजसूय महोदयं सर्वे मुमुदिरे ब्रह्मन् कृते बाह्ये समागतः दुर्योधनं वर्जयित्वा राजानः सर्षयसुरः इति श्रुतं न भगवस्तत्र कारणमुच्यताम्। ऋषिर्वाच पितामहस्थिते यज्ञः राजसूय महात्मनः बान्धव परिचर्यायां तस्य आसन् प्रेमपन्तनाः भीमा महान असाध्यक्षो धनाध्यक्ष सुयोधनः सखदेवस्तु भोजायां नकुलः द्रव्य साधने गुरुशुश्रूषणे जिष्णुः कृष्णपादावणे जने हरिवेशेन द्रुपदजा कर्णोदाने महामणाः ये दानः विकर्णस्य कार्तिक्यो रुद्रादयः बाहलिकपुत्रा भोजत्या ये च सन्दत्तनादयः विरोपिता महायज्ञे नानाकर्मसु तदा प्रवर्तन्ते स्म राजन्त्रराष्ट्रः प्रियचिकीर्षकः ऋत्विक् सदस्य बहुवित्सु सुवर्तमेषु सृष्टेषु सुन्दरसमर्पण दक्षिणाभिः चैत्य च सात्वतपदे चरणं प्रविष्टं चक्रस्ततस्तु अवप्रदस्तवणमत्युन्नत्यां मृदङ्गसङ्गपणवतु तुन्दुर्याणक गोमुखाः वादित्राणि विचित्राणि नेदरावपृतोत्सवे तक्य नदृष्टः रायकः यदशो जगुः वेन तलोन्नादस्तेषां च दिवमस्पृशत् क्षेत्रत्वचा पदाग्रे इवेन्द्रस्यन्तनार्पभिः स्वलङ्कृतिर्बलिर्भुवा निजयुः गोखमालिनः यद सञ्जय काम्बोजं पुरिखैगय कोसलः अम्बयन्त भुवं सैन्यर्यजमानः पुरत्सरः सदस्यत्विक् त्यजश्रेष्ठ ब्रह्मघोषेण भूयसा देवर्षिपितृगन्धर्वास्तुष्टवः पुष्पवर्षिणः स्वलङ्कृता नरा नार्य कान्द्रशक्कुभूषणां परहि विलिम्पन्त्य अभिषिञ्चन्त्यः विजह्रुरपिविधिः स्पृशैः तैलगौरसगन्धो गन्धोः हरित्रासान्त्र कुङ्कुमैः कुम्भिर्लुप्तः प्रलिम्पन्त्यो विजह्रुर्वरयोषितः उक्तान् निर्गमन्नुपलब्धमेदत् देव्य यदा दिवि विमानबलैर्नृदेव्यः
ता मातुलेयं सखिभिः परिशिष्यमाणः सव्यडः सविकसत् वदना विरजहो ता देवरानुद सगिन शशिचर त्रिभिः क्लिन्नाम्बरा विरुद्धगात्र कुशोरुमत्याः औचिक्य मुक्त खबराच्यमं माणलमाल्याः श्रवं तद् मलदीयम रुचिरर्बिहारिः स सम्राट् अधमारुढः सतस्वमकुमारिणं विरोचत स्वपत्यभिः क्रियाभिः कृतराडिव पत्य संजातपप्रत्यैश्चरित्वा देवतमृत्वजः आचन्तम स्नावयां चक्रुर्गङ्गायां सवकृष्णयः देवदन्तपयो नरदन्तुभिः स्वम मोचपुष्पवर्षाणि देवर्षि पितृमाणवः तस्नु तत्र ततः सर्वे वर्णाश्रम यदा नरः महापादक्यवे यतः सत्यमुच्यते कल्पिषात् अथ राजा हते सौम्ये हरिदाय स्वरं कृतः ऋत्विके सदस्य विप्रादीन् आनच्च आभरणाम्बरैः बन्धज्ञादीन् नृपान् पितृ सुहृदः अन्यंश्च सर्वशः अभीक्ष्णं भोजयामास नारायण परो नृपः सर्वजना वत्सररुचो मणिकुण्डलशक् वृष्णेश कञ्चुक दुहूल महर्क्यहारः आर्यच कुण्डलयुहालक वृन्दज्यष्ट वक्रश्रियः कनकमेखलया विरजुः अदत्वच महाशैलः सदस्य ब्रह्मवादिनः ब्रह्मक्षत्रिय विश्रुत्र राजनये समागतः देवर्षि पितृबोधानि लोकपालः सहानुगः ओजस्तम् अनुज्ञाप्य स्वधामानि ययुर्नृप हरिदासस्य राजस्य राजसूय महोदयं नैवातृप्यन् प्रशंसन्तः पिबन् मध्य अमृतं यदा हृदयदस्य राजः सम्पन्ति पान्तवान् प्रेम्णा निवासयामासः कृष्णं च त्यागकातरः भगवान् अपि तत्राङ्ग न्यवात्सित् तत्प्रियङ्करः प्रस्थाप्य यद्भिरंसः साम्पाद्यंश्च वशस्थलिं यत्तं राजधर्मसुतो मनोरथं महार्णवं सुदस्तरं समुत्तिर्यः कृष्णेनासीत् गतज्वरः एकदन्तपुरे तस्यपेक्षया दुर्योधनश्रियम् अदप्यत् राजसूयस्य महित्वं चाच्युतात्मनः यस्मिन् नरेन्द्र त्रिजेन्द्र सुरेन्द्रलक्ष्मी नाना विभान्ति किल विश्वसृजोपक्लुप्ताः दावेपतिन् द्रुपदराजसुतोपतस्ते यस्यां यशक्तहृदयः उरुराडतप्यत् यस्मिन् स्तः मधुपतेर् महिषी सहस्रं श्रोणीभरेण सलगहे कृतङ्ग्री शोभं मध्य सचार कुचकुङ्कुम स्वर्णहारं श्रीमन्मुखं प्रचलकुण्डल कुन्दलाट्यं सभायां मयक्लुप्तायां स्वाभिः धर्मसुध अधिराट् ऋदो अणजर्बन्तभिश्च कृष्णेनाभि स्वचक्षुषा आसेन काञ्चने साक्षात् आसने अहमानिव पारमेश्च श्रिया जुष्टः स्तूयमानश्च बन्तभिः तत्र दुर्योधनमानिः परीदुः भ्रातृभिर्नृप किरीटमानि न्यवसत् असिहस्तः शिवनृषा स्थले अप्य कृष्णात् वस्त्रान्तं जलं मत्वा स्थले अपदत् जले च स्थलवत् प्रान्त्या माया विमोहितः जहास भीमस्तं दृष्टः स्त्रियो द्रुपदयो अपरे निवार्यमान आप्यङ्गः राज्ञा कृष्णानुमोदितः स व्रीडितो अवाक्वदनः ऋषः ज्वलन् निष्क्रम्यः दृष्टिं प्रययो गजाह्वयम् आहेद सप्तसु महान् अभूत् सदाम् अजातशत्रुर्विमना इवाभवत् बभुव दृष्टिं भगवान् भुवो परम समुज्जिहीर्ष प्रमदि स्म यतृषा एतत्याभिहितं राजन् यत् पृष्टाहमिह त्वया सुयोधनस्य दौरात्म्यं राजसूय महाक्रतु श्रीहरे नमः शरणमः गोपिकार्जुनस्मन् गोविन्द गोविन्द अदशब्दतमोऽध्यायः शिशुकोवाच अदान्यदेवी कृष्णस्य शृणुः कर्मात्पुतं तपः क्रीडा नरशरीरस्य यदा सौपपतिर्हरः शिशुपालसखः साल्वः रुक्मिण्योद्वाह आगतः यदिभिर्निर्जितः सख्ये जरासन्ततयस्तदा साल्वप्रतिज्ञम् अकुर्वत् शृण्वतं सर्वभूपुर्जन्म अयादभिमस्मां करिष्ये पौरुषममुपश्यत इति मूढः प्रतिज्ञाय देवं पशुपतिं प्रभुम् आराधयामास नृपः पांसुमुष्टिं सुकृते प्रसन्न संवत्सरान्ते भगवान् आशुतोष उमापतिः वरेण छन्दयामास साल्वं शरणम् आगतं देवासुरमनुष्याणां गान्धर्वोरग रक्षसाम् अभेद्यं कामकं बभ्रे सयानं वृष्णिभीषणं तदेते गिरिशादिष्टो मयः परपुरं जयः पुरं निर्माय साल्वायः राधा सौपमयस्मयं स लप्त्वा कामकं ध्यानं दमो दाम दुरासदम यह द्वारपदिं साल्वः वैरं वृष्णिकृतं स्मरन् निरत्य सेनया साल्वः महत्यः वर्धशव पुरीं पवञ्च उपवनान् उद्यानानि च सर्वशः
सुगोपुराणि सुधाराणि प्रासाद अट्टाल दोलिकाः विहाराणस्य विमानाक्रियान् निवेदः शस्त्रपुष्टयः शिलात्रमश्चाशनयः सर्प आसार शर्कराः प्रचंड चक्रवातावत् रजस आच्छादिता दिशः इत्यत्यमान सौबेलः कृष्णस्य नगरी वृषं नाप्यपद्यत सम्राजस्त्रिपुरेण यदा मही प्रत्युम्न भगवान् वृक्षः पात्यमाना निजा प्रजः मा वैष्टित्यभ्यदात् वीरो अदारूढ महर्षः सात्विकश्चारदर्शनश्च साम्ब अक्रूरसहानुजः कार्तिक्यो भानुबिन्दश्च सदगतश्च सुखसारणव आवृच्च महेश्वास रदयोतपयोतपाः निर्जयुर् दंसिता गुप्तः हृदयबाष्पदादिभिः हृदय प्ररोदे रत्तं साल्वाणम युतादिभिः सदा यथा सुराणम विबुधस्तुमुलं लोमहर्षणम रास्य सौपपदेर्मायः दिव्यास्त्रैः दिव्यास्त्र रुक्मिणी सुतः क्षणेन नाशयामास नैशं तम विवष्णुः दिव्याद पंचगं सत्यः स्वर्णपुङ्गैर् अयोमुखैः साल्वस्य रजनीपालम सरः सन्नतपल्लभिः सतेनादाडयत् साल्वम् एकैकेन अस्य सैनिकान् दशभिर्नेतॄन् बाहुनानि त्रिभिस्त्रिभिः तदत्पदं महत्कर्मः प्रद्युम्नस्य महात्मनः दर्शतं पोचयामासः सर्वे स्वपर सैनिकाः बहुरूपैकरूपं तत् दृश्यते न च दृश्यते मायाकृतं दुर्विभाव्यं हरेरभुत् क्वचित् भम क्वचित् व्योम्नि गिरिमुत्नि जले क्वचित् आलाद चक्रवत् भ्राम्यत् सौपं तत् दुरवस्थितं यत्र यत्र उपलक्ष्येतः ससौरूप सकसैनिकः साल्वस्ततस्ततो अमुञ्चन सरान् सात्पदयोतपः सररक्ष्यार्क संस्पर्शे आशी विशद्दुरासुधिः पेत्यमाण पुराणिकः साल्व अमुह्यत् परेरिदिः साल्वानेः प्रशस्त्रौगैर्वृष्णिभिरः वृषातिदाः न तत्यजरणं स्वं समलोहत्वय जिगीषपः साल्वामत्य शिवतिमान् नाम प्रत्यम्नं प्रपीडितः आसत्य कथिकः मौर्य व्याहत्य रणदत् बलि प्रत्यम्नं कथिकाशिष्ण वक्षस्थलं मरिन्तमम् अववाह रणोत्सोधः धर्मवित्त तारकात्मजः लप्तसंज्ञ मुहूर्तेन काष्णिः साधिमप्रवित् अहो असात्पितं सोधः यत् रणन्मे अवसर्पणं न यदनां कुले जातः श्रूयते रणभिक्षुतः विना मत् क्लेबचित्तेनः सूदेन प्राप्तकिल्बिषात् किं न वक्षिः आविसंगम्य पितरः रामकेशवो वृत्तात् सम्यक् अपक्रान्तः पृष्ठस्तत्रात्मनः श्रमं व्यक्तं मे कथयिष्यन्ति हसन्त्यो भ्रातृजामयः लैप्यं कदं वीरः तवान्धिः कथ्यतं मृते सारद्रुवाच धर्मं विज्ञानदा आयुष्मन् कृतमेतन्मया विभो शोधकृच्छकदं रक्षेत् अदिनं सारथिं दधिः एतत् कृत्वा तु भवान् मया वो वाहिदो रणात् उच्छष्ट परिपरेणेति मोक्षदो गदया हतः श्री हरे नमः शंकर गोपिका गोविंद गोविंद अध शब्दोपस्पृश्य सदुपस्पृश्य शरणं धंसित तदकर्मः नयमामचो वदः पार्श्वं वीरस्यत्याह सारथिमे यदमन्तम स्वसैन्याणिः त्युमन्तम रुक्मिणी सुतः परिहत्य प्रत्यवित्यन्नाराचैर्य अष्टभिः स्मयन् चतुर्विशतरो वाहन सुतमेकन उचाहनत् ताप्यं धनस्य कैदं च सरेनान्येन वैशिरः कदा सात्विक साम्पत्या जक्ष्णुः स्वपदेर्बलम् वेद समुद्र स्वपेयः सर्वैः सञ्जनकन्तरः एवं यदनां साल्वाणः निक्ततामितरेतरं यत्तन्त्रेणवरात्रं तदभूत् तुमुलं उल्पणम् इन्द्रप्रस्थं कदा कृष्ण आहुत धर्मसूनुना आदर्शयादः निवृत्तः शिशुपाले च संस्थितः गुरुवृत्तान् अनुज्ञाप्यः गुरुवणिश्चः ससुतं कृतं निमित्तानि अधिघोराणः पश्यन् द्वारपतिं यैः आह चाहम् इहादयात् आर्यमिश्राभिसङ्कतः गाजन्यश्चैत्यपक्षीया नूनं हन्योः पुरीं मम वीक्षितत् कथनं स्वर्णं निरूप्यः पुररक्षणं स्वावं च साल्वराजं च तारुकम् अप्राह केशवः अदं प्रापयद्मे सूदः साल्वस्य अन्तिकमाशु वै सम्भ्रमस्ते न कर्तव्यः मायावी सौपराडगिर्न् इत्युक्तश्चोत् यामास रथमास्ताय दारुकः विशन्तं तत्र सर्वे स्वे परे चारुणानुजं साल्वस्य कृष्णमालुक्यः अधप्राय बलेश्वरः प्राहदत्त कृष्णसोदाय शक्तिं देम रवां ददेः तामापदन्तीं तपसि महोल्कामिव तं हस वासयन्तीं दशसौरीः सायकैः सतताच्छिनत् तं च षोडश विद्वान् बाणैः स्वं च के भ्रमत्
अवित्यचर संदोहि कम सोचहि रश्मिभिः सार्व सर्व सौरिस्त दो सव्यम ससांगम सांगतन बणः विपेतन्यवदत् हस्तात् सांगम आसित् तदत्पुदम आहाकारो महान् आसित् बोधनं तत्र पश्यतां विनत्यः सौपराडिच्चैत् इदमाह जनातलम यत्पया मूढन सख्यर प्रादुर्भार्य हृदयक्षतां प्रमत्त सभामत्यत्वयः व्यापादितः सखा तं त्वात्य निषिद्पाणिर् अपराजितम् आनिनम् अयम् अपुनरावृत्तिम् यदि दिष्टेर् ममा कृतः शिवहणवाच वृतात्तं कथस्य मन्त्रं पश्यस्यन्तिके अन्तगम् औरसन्तर्शयन्ति स्म सूराणः बहुभाषिणः इत्यत्र बहवन् चाल्वं कदयाभीमपेकयः तताड जत्रो संरब्धस्य चगम्बे वमन्नसुखे पदायां सन्निवृत्तायां सर्वस्वन्तरदीयत पदो मुहूर्तम् आवत्यः पुरुषः सरसाच्युतं देवैक्यप्रहित अस्मितिः नत्नप्राह वचो रुदन् कृष्णकृष्ण महाबाहो पितादे पितृवत्सः पत्वापनीत शाल्वेन सौनिकेन यथा पशुः विषमे प्रियं कृष्णो मानुषं प्रकृतिं कथः विमनस्को ऋणीस्नेहात् बभाषे प्राकृतो यथा कथं रामम् असम्प्रान्तं जत्वा चय्यं सुरासरहे साल्वेनाल्पि यसा नेदः पिता मे बलवान् विधिः इति ब्रुवाणिको विन्ते सौपराट् प्रत्युपस्थितः वसुदेवमिवानीय कृष्णं जयतमुवाचः सः एष ते जनिता तादो यदत्तमिह जीवसि आदिश्य वीक्षतस्ते अमुं येषश्चेत् पाहि बालिशः एव निर्वत्स्य मायावी तत्केन अणगुदुन्दुभेः उत्कृत्य शिर आदः स्वस्थं सौभं समाविशत् अधोमुखत्वं प्रकृता उपप्रदः स्वबोध आस्ते स्वजनानुशङ्कतः महानुभावस्तद तदबुद्ध्यदासुरीं मायां स साल्व प्रसुताम् अयोधितां न तत्र दोदं न पितुः कलेवरं प्रपुत्र आजो समभस्यत् अच्युतः स्वाप्नं सदा चाम्बरचारणं नृपम सौपस्थमालोक्य निहन्तमुद्यतः एवं वदन्ति राजर्षे रसया केचनान्वितः यत् स्वापाचो निवृत्य नूनं तेन स्मरन्त्युत क्व सोऽहमोहो स्नेहो वः वयं वः ये अग्नसम्भवाः क्व चाखण्डितं ज्ञानेश्वर्यस्तु अखण्डितः ज्ञानेश्वर्यस्तु अखण्डितः यत्पादसेवर्जितया आत्मविद्यया हित्वन्त्य अनात्य आत्मविपर्यया गृहं लभन्त आत्मीयम् अनन्तमैश्वरं खुदो न मोह परमस्य सद्गतेः तं शस्त्रभोगः प्रहरन्तमोजसा साल्वं सदैः सौरिरमोघ विक्रमः विद्वा छिनत् धर्मदलः शिरोमणिम स्वपं च शत्रुकथिका रुरोचः तत् कृष्णहस्ते हृदया यशोर्नितं पपाततोगे कथिका सघर्षता यशोच तत् भूतलमास्थितो गतां पत्यं साल्वः अच्युतम् अप्यगात् त्रिदम् आदावद सगतं तस्य बाहुं बल्लेन चित्पात् तदाङ्गमत्पुतम् अदाय सर्वस्य लयार्क सन्निपं प्रभौ सार्क इवोदयाचलः दहरदेनेव शिरः सगुण्डलं किरीटयुक्तं पुरमायिनो हरिः वज्रणवृत्तस्य यदा पुरन्दरः बभूव हाकीति वचस्तदा नृणां तस्मिन् निवेदिते पापे सौभे च गदिका हरे यदतुन्दभूयो राजन् दिभिः देवगणेरितः सकिलम् अवचितिं कुर्वन् तन्दवक्त्रो वृषाप्यगात् श्री हरे नमः श्री नमः गोविन्द गोविन्द अतः अष्टसप्ततितमोऽध्यायः श्रीशुकोवाच शिशुपालस्य साल्वस्य पौत्रकस्यापि दुर्मतिः परलोककथानं च दुर्वन् पारोक्ष्य सौहृदम् एकपदादिसंकृप्तो कथापाणिः प्रकम्पयन् पत्याम् इमां महाराज महासत्त्वव्यदृश्यत तं तथा आयान्तम् आलोक्यः कथामादाय सत्परः अवर्तत्य रदत् कृष्णः सिन्धुं यलेव प्रत्यदात् कथामृत्यं व्यकारशमुखन्तं प्राह दुर्मतः दृष्ट्या भवानत्य मम दृष्टिपदं गतः तम आदरयो न कृष्णः मित्रत्वं मां विजिकांससि अधस्त्वं कदयामन्तर्हनिष्ये वज्रकल्पयः तस्कान् अन्तुर्यम् उपयं यज्ञ मित्राणां मित्रवत्सलः बन्धुरूपम् हरिं हत्वाप्यादिं देहचरं यतः एवं योक्षस्तुतन्
वाक्य हे कृष्ण दोत्रैरिव त्युपम कदया ताडगन मूर्ति सिंहवत् गणदश्च सह कदाभिर्हदो कदयाभि हदो अप्याजौ न चचाल यतत्पहक कृष्णो अभि तमहन कुर्भ्यः कामो कौमोदक्य स्थानांतरे कदा निर्भिन्न हृदय उत्तमन्न रुधिरं मुखात् असारक्य सबाह्वङ्ग्रेण अरण्यं जपदत्तु विसुः कदसुष्वतरं ज्योतिः कृष्णम् आवेशत् अद्भुतं पार्श्वतं सर्वभूतानां यदा चैत्यवदेन्द्रपः विद्रदस्तु तत्पादः पादृशोगयं परिप्लुतः आगच्छत् असिचर्माभ्यां पुष्पसंस्तज्जिकांसया तस्य चापदतः कृष्णचक्रेण सुवर्णेमिनः शिरोजखर राजन्त सगिरिडं सकुण्डलम् एवं सर्वं च साल्वं च एवं सर्वं च साल्वं च तन्त्रभक्तं सवर्णजहं हत्वा दुर्विषान् हन्यैर् सुरमाणवैः मुनिभिः सिद्धगन्धर्व विद्याधर महोरगैः अप्सरोभिः पितृगणयक्षैः किन्नरचारणैः अभिगीयमाणविजयः कुसुमिर् अभिवर्षितः गुरुदश्च विवेशालं कृतां परिमे एवं योगेश्वर कृष्ण भगवान् जगदीश्वरः ईयते पशुदृष्टेन निर्जितो जयति सह श्रुत्वा युद्धोत्तमं रामः कुरुणं सकपाण्डवैः यत्ताभिषेकव्याजनः मध्यस्थ वैयोकिल सात्वा प्रभासे सन्तप्यः देवर्षि पितृमाणवान् सरस्वतीं प्रतिशोधन ययुः ब्राह्मण सम्प्रतः रुदूदगमन् बिन्दु स्त्रीतगोपं सुदर्शनं विशालं ब्रह्मतीर्थं च चक्रं प्राचीं सरस्वतीं यमुनामनु यान् जैवः गङ्गामनु च भारतः जगाम नैमिषं यत्र ऋषिः सत्रमासते तमाकथम् अभिप्रेत्य मुनिः तीर्थसत्रिणः अभिनन्त्य यदा न्यायं प्रणम्योत्थाय चार्चयन् सार्च्युतः सपरिवारः उदासन परिग्रह रामहर्षणम् आसीनं महर्षे शिष्यमैक्षतः अप्रचुत्ताय नमः सोदम् अकथ प्रह्पणाञ्जलिम् अध्यासिनं च दान् विप्रांश चुकोपोत्प्रेक्ष्य माधवः कस्मादासो इमान् विप्राण अध्यास्ते प्रतिलोमजः धर्मपाठं तदैव आस्मान् पादमर्कयुतुर्मतिः ऋषिर्भगवतो भूत्वः शिष्यो आदित्य बहूनि च सैदिकासपुराणानि धर्मशास्त्राणि सर्वशः अदन्तस्य अविनीतस्य वृदः पण्डितमानः न गुणाय भवन्ति स्म नरस्यैव अजितात्मनः एतत् हि लोके अस्मिन् अवतारो मया कृतः वद्यो मे धर्मध्वजनस्ते ये पादकिनो अधिकाः एतावदुक्ता भगवान् निवृत्तः असत्वदादपि भावित्वत्तं कुशाग्रेण करस्तेन आहनत् प्रभुः आह्ये देवादिनः सर्वे मुनयः स्किन्नमानसः ऊचु संघर्षण देवम् आधर्मस्ते कृत प्रभु अस्य ब्रह्मासनं दत्तम् अस्माभिः यदनन्तरम् आयुश्च आत्माक्रमं तावत् यावत् सत्रं समाप्यते अजानैतावाचरितस्तया ब्रह्मवदो यतः योगेश्वरस्य भवतः नाम्नायो अभिनयामकः यत्येतत् ब्रह्महत्यायाः पावनं लोकपावनः चरिष्यति भवान् लोकसङ्ग्रहो अनन्यचोदितः श्रीभगवानस्य कलशे वदनिर्वेशं लोक अनुग्रह काम्यजा एवं प्रथमे कल्पे यावान् सदो विधीयतां दीर्घमायुर्बधे सत्त्वमिन्द्रियम् एव च आशासितं सतत् एतत् ब्रोध साधके योगमायया ऋषिवचो अस्त्रस्य तव वीर्यस्य मृत्युर्अस्माकम् एव च यदा भवेत् पश्च सत्यं तथा राम विधीयतां श्रीभगवानुवाच आत्मवेपुत्र उत्पन्नः इति वेद अनुशासनम् श्रीभगवानुवाच आत्मवेपुत्र उत्पन्न इति वेद अनुशासनम् तस्मादस्य भवेत् भक्तः आयुरिन्द्रियं सत्त्ववान् किं वः काममुने षष्ठः ब्रूदाहं करवान् यत् अजानतस्तु अभिचितिं यथा मे चिन्त्यतां बुधाः श्रुषेवचो इल्वडस्य सुधो घोरः बल्बलो नाम दानवः स दोषयति सत्रमेत्य पर्वणि तं पापं जहितासर्क तन्न शुश्रूषणं परम भूय स्वर्णितविन्मूत्रं सुरामांसाभिवर्षिणम् अधश्च भारतं वर्षं परित्य सुसमाहितः चरित्वादशमासंस् तीर्थस्नायी विशुत्यसे शारीरवर्षं गोविगार्जुनस्म गोविन्द गोविन्द अधिगुण अशीतितमो अध्यायः श्रीशुवाच अद पर्वन् युवावर्तेः प्रचण्ड पांसवर्षणः भीम वायुरभूत् राजन्
भूयकन्तस्तु सर्वशः ततः अमित्यमयं वर्षम बलबलेन गिरिर्विदम् अभवत् यक्षशालायां अन्वदृश्यत सोलतर्के ताम्रलक्ष्य बृहत्कायं भिन्नाञ्चन चयोपमम् तप्तताम्रशिखा स्पर्शम तं शोक्रबृहणीमुखम सस्मरामसलम रामः परसैन्यविदारणम साढं च दैत्यवदारणम् दूर्णम् उपदस्ततुः तमाकृष्य हलाक्रीणः बल्बलम् अखनेचरम् मुसलेन हनत् कृतो मोत्ने ब्रह्मतुकं बलः स्वापदत्तु भविं निर्गण्य अलाडः असुख समुत्सृजन् मुञ्चनाथ स्वरं शैलः यतः वज्रहतो अरुणः संसत्यमणिगे रामं प्रयुज्य आविदताशिषः आप्यसञ्चल महाभाग प्रत्यक्षं विबुधा यतः वैजयन्तीम् अधर्मालां श्रीतामाम्लानं पङ्कजां रामाय वाससि दिव्यानाभरणानि च अधः तैराप्यानुज्ञात कौशिकीं यत्य वरमणिः स्नात्वा सरोवरम् आघात्य यतः सरयुराश्रवत् अनुशोधेन सरयुं प्रयागमुपगम्य सः स्नात्वा सन्तप्य देवादेन जगामः पुरःश्रमम् गोमति गण्डकीं स्नात्वा विवासम स्वर्ण आपृतः गयां गत्वा पितॄन्निष्ठान् वैश्वः गंगा सागर संगमेः उपस्पृश्य महेन्द्रात्रो रामं दृष्ट्वा प्रवात्य च शब्दगोदावरीं वेणाम पम्बाम वेमरतिं गततः स्कन्दं दृष्ट्वा ययो रामः श्रीशैलं गिरिशालयं द्रविडेशमहापुण्यं दृष्ट्वा पुत्रीं वेङ्कटं प्रभुः कामकोष्ठीं पुरीं काञ्चीं कावेरीं च सरित्पराम श्रीरङ्गाख्यं महापुण्यं यत्र सन्निहितो हरिः वृषभात्रिं हरे क्षेत्रं दक्षिणमधुरं ततः सामुद्रं सेद्मागमन्ये महापातकनाशनं तत्रायुधमदात्तेन ब्राह्मणेभ्यः खलायुधः कृतमालं ताम्रपर्णिं आलयं च कुलाचलम् अत्रागस्त्यं समासेनं समस्कृत्य अभिवाद्य च द्योतिदस्तेन चाशीर्भिरनुज्ञातो वधो अर्णवं दक्षिणं तत्र कन्याख्यां दुर्गां देवीं ततश्च सः तत फाल्गुणमासात्यः पञ्चाप्सरसमुत्तमं विष्णुसन्निहितयत्र स्नात्वा गवायुधं तदाभिव्रज्य भगवान् केरलांस्तु नित्रिकत्तगान् गोकर्णाख्यं शिवक्षेत्रं सान्नित्यं यत्र तुच्यते आद्यं त्वयि वायिनं दृष्ट्वा सूर्बरागम् अघात् बलः तावीं पयोष्णीं सिर्विद्यम् उपस्पृश्याद् दण्डकं प्रवेश्य देवम् अगमत् यत्र माहिष्मति परिः अनुदित्यम् उपस्पृश्य प्रभासम् पुनरागमत् श्रुत्वा कुजैः कथ्यमानं गुरुपाण्डव संयुगे सर्वराजन्य निर्धनम भारं मेलहे हृदम्बवः स भीमदुर्योधन गदाभ्यम इत्यधर्मृतेः वारयिष्यन् बेणसनं जगाम यगुनन्दनः युधिष्ठिरस्तु तं दृष्ट्वा यमः कृष्णार्जुनौ अभिवाद्य अपमस्तूष्णीं किं विवीक्षुरिह गतः गता वाणी उपो दृष्ट्वा संरक्तो विजयैषिणौ मण्डलानि विचित्राणि चरन्तौ विदम् अब्रवीत् इवान् तुल्यबलो विर्हे राजन् हे विरोधरः एकं प्राणादिकं वन्दे उदैकं शिक्षयादिकं तस्मादेकतरस्येह युवयोः राम समवीर्ययोः न लक्ष्यते जयो अन्यो वा विरमत्वबलो रणः तदत्वाक्यं चक्रुगतुर्वत्तवैरो नृपत्तवत् अनुस्मरन्तो अन्यन्यव दुरुक्तं दुष्कृतानि च यष्टं तदनुमन्वाणो रामद्वारवतीं ययो वक्रसेनादिभिः प्रीतिर्न्यादिभिः समुपागतः तं पुनर्नैमिषं प्राप्तं ऋषयः अयाचयन् मुदा कृत्वाङ्गं कृतिभिः सर्वे निवृत्ता अखिल विग्रहं तेभ्य विशुद्धिविज्ञानं भगवान् व्यदरत् विभुः येनैनात्मन् यदो विश्वम् आत्मानं विश्वगम विदुः स्वपत्न्यावप्रतस्नादो न्यादिपन्तु सुहृत्प्रदः रजस्वज्योत्स्ना ये वेन्तुः सुवासा सुष्फलं कृतः यत्र गुदान्यसंख्यानि बलस्यः बलशालिनः आनन्दस्य अप्रमेयस्य मायामर्त्यस्य सन्ति यो अनुस्मरेत् रामस्य कर्माणि अद्भुतकर्मणः सायं प्रातराणं तस्य विष्णुः स दयितो भवेत्। श्री हरे नमः। शर्म गोविंदा गोविंदा।
अद असिद्धमध्ययः इन्पददत्ते राजवाच भगवन् ज्ञानी चान्यन् हे मुखन्तस्य महात्मनः वीर्यानन्दवीर्यस्य शोधमिच्छामहे प्रभुः कोणः श्रुत्वा सुकृत् ब्रह्मण्य उत्तमश्लोक सत्कथाः विरमेत विषयशक्न्या विषन्नः काममार्गणिः सवाक्यया रस्य गुणान् गृणीते करो च तत्कर्म करो मनश्च सरेत्वसन्तं सरजङ्कवेश शृणोति तत्पुण्यकथा स कर्णः शिरस्तु तस्योभय लिङ्गमानस्मे एत तदेव यत् पश्यति तत्ति चक्षुः अङ्गानि विष्णुरद तज्जनानां पादोत्तकं भजन्ति नित्यं सुदवाच विष्णुराधेन संपृष्ट भगवान् बादरायणः वासुदेवे भगवति निमग्न हृदयो अब्रवीत् श्रीशुकोवाच कुशलवाक्यान् श्रीशुकोवाच कृष्णस्य आश्रित सखा कश्चित् ब्राह्मण ब्रह्मवित्तमः विरक्त इन्द्रियार्थेषु प्रशान्तात्मा जितेन्द्रियः यदृच्छयोपपन्नेन वर्तमान गृहाश्रमे यदस्य भार्या कुशैलस्य शिक्षामच्च तथाविधा पतिव्रता पतिं म्लायता पतनेन सह तैरत्रासे रमाणा सह व्यवमाना अपि गम्यच्च अणुब्रह्मन् भगवतः सखा साक्षात् ब्रह्मण्यस्य शरण्यश्च भगवान् सात्वदर्शभः तमुपैः महाभागः साधनं च परायणं तास्यदि द्रविणं बोरे सेतते कुडिम्बिने आस्ते अधुना द्वारवत्यां भोजवृष्णे अन्धकेश्वरः स्मरद पादकमलम् आत्मानमपि यच्छति कौन अर्थकामान् भजतः नात्यभीष्टान् जगद्गुरुः नात्यभीष्टान् जगद्गुरुः स एवं बाधिरा विप्रः बहुशः प्रार्थितो मृदु अयं हि परमो लाभ उत्तम श्लोकदर्शनम् इति सञ्चिन्त्य मनसा गमनाय मदिं तदे अप्यस्तोपायनं किञ्चित् गृहे कल्याणे दीयताम् याचत्वा सदृढमुष्टेन विप्राणं पृथुकदण्डलान् शैलखण्डेन तान् बत्वः पत्रे प्रादात् उपायनं सदा न आदाय विप्राक्रियः प्रयुः द्वारकं किल कृष्णसन्दर्शनं मह्यं कथं स्यादिति चिन्तयन् त्रिणे कुल्मान् यदि कक्षाश्च स त्वजः विप्र अहम् अन्तःकृष्णेन गृहेष्वाच्यत धर्मिणां गृहं त्वयष्टसहस्राणां महिषीणां हरे त्वजः विवेशैकतमं श्रीमत् ब्रह्मानन्दं गतो यदा तं विलोक्याच्युतः दूरात् प्रियापर्यङ्गमास्थितः सहसोत्थाय चाप्यत्य दर्प्यं पर्यगृहीन् मुदा सौख्यप्रियस्य विप्रशेत् अङ्गसङ्ग आदि निर्वृतः प्रीतो व्यमञ्चत् अबिन्दुन् नेत्राप्यं पुष्करेक्षणः अधोपवेश्य पर्यङ्गे स्वयं सख्ये समर्पणम् उपहृत्य आवनित्यास्य पादावने जनिः अगृहीत् शिरसा राजन् भगवान् लोहपावनः व्यलिम्पन् दिव्यकन्तेन चन्दनाकुरु कुङ्कुमैः तोबहि सुरविभिर्मित्रं प्रदीपावलिभिर्मुदा आचत्वावेत्य ताम्बूलं कां च स्वागतम् अब्रवीत् कुशलमरणं श्यामं त्वजं तमनि सन्दतं देवी पर्यशरत् साक्षात् चामरव्यजनेन वै अन्धकरजनो दृष्टः कृष्णेन अमलकीर्तिना यस्मिता अवतादिप्रेत्य अवधूतं सपाजितं किमनेन कृतं पुण्यम् अवधूतेन भिक्षुना शिखाहीनेन लोकास्मिन् गर्हितेन अधमेन च यो असत्रिलोकगुरुणः श्रीनिवासेन सम्प्रतः पर्यङ्कस्तं श्रियं हित्वा परिशोक्त्वा खर्जो यदा हरयान् चक्रदुर्गदा गादा पूर्वा गुरुकुले सदोः आत्मनो ललिता राजेन करोः गृह्य परस्परं श्रीभगवानुवाच आदिब्रह्मण गुरुकुलात् भवतः लब्धदक्षिणात् सभावृत्तेन धर्मज्ञ स्पार्योडा सतुषीर्नवा राजोगशेषते चित्तम् अहं विहितं यतदा नैवादिप्रियस्य वित्वन् धनेश विदितं हिमे केशत् कुर्वन्ति कर्माणि कामिर् आहतचेतसः त्यजन्त प्रकृतिर्दैवी यदा अहं लोकसङ्ग्रहं कच्चित् गुरुकुले वासं ब्रह्मन् स्मरसि नौ यदः त्यज विज्ञेयं तमसः स पारमश्नुते सवे सत्कर्मणां साक्षात् त्रिजातिरिह सम्भवः आत्यादनुर्ग यदा यत्राश्रमीनां यदाहं ज्ञानतो गुरुः अन्वत्तकोपिदा ब्रह्मन् वर्णाश्रम वदामिह ये मया गुरुणा वाचा तरन्त्यञ्चो भवार्णवम् नाहमिज्जा प्रजादिप्यां तपसोपसमेन वा विषयं सर्वभूतात्मा गुरुशुश्रूषया यतः अभिनः स्पर्यते ब्रह्मन् वृत्तं निवसतं गुरु
उरुदारश्चोदिदान उरुदारश्चोदिदान मिंतना नयने क्वचित् प्रवेष्टान महारण्यम अवर्तौ सुमहत् तज पादवर्षम अवतीव्रं दृष्टुरः स्तनयत्नवः सूर्यचास्तं कदस्तावत् तमसा चावृता दिशः निम्नं कोलं जलमयं न प्राज्ञायते किंचन वयं प्रशंसात्र महानिलाम्बुभिर्निखन्यमाण मुहुरम्बुसम्प्लवे दिश अभिदन्ताद परस्परं वनेः गृहीतहस्तः परिवप्रिमातुराः यदप्रदित्वा वदिते रवौ शान्तिवनिर्गुरुः अन्वेषमाणो न शिष्याणाचार्यो अवश्यदातुरान् अहो हे बुतका यूयम् अस्मत्ते अजिदुःखितः आत्मभि प्राणं प्रशस्तमणातृत्य मत्परः यददेभिः सच्चशिः कर्तव्यं गुरुनिष्कृतं यत्वै श्रेष्ठभाविनः अर्थ आत्मार्पणं गुरु यत्वै विशुद्धभावेन सर्व अर्थ आत्मार्पणं गुरु पृष्ठहम्बो यत्वै विशुद्धभावेन सर्व अर्थ आत्मा अर्पणं गुरु तुष्ट अहम्बो तेजश्रेष्ठः सत्य सन्तु मनोरथः छन्दांसि यादयामानिः भवन्तिः परत्र च वित्तं विधान्य अनेकानि यं वसदं गुरुवेश्मसु गुरोर् अनुग्रहेणैव पुमान् पूर्णः प्रशान्तये गुरोर् अनुग्रहेणैव पुमान् पूर्णः प्रशान्तये ब्राह्मणवाच किमस्माभिः अनिवृत्तं देवदेव जगद्गुरुः भवतः सत्यकामेन येषां वासो गुराबभूत् यस्य छन्दोमयं ब्रह्म देह आवपणम विभो श्रेयसन्तस्य पुरुषो वासो अत्यन्त विडम्बनम् श्री हरि नमः शर्म गोविंद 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 ओके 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 गुरुवाರದ अदे एकाशीतमध्यायः शिशुवाच सहितम त्वजमुख्येन सह संगतेन हरिः सर्वभूतमनोभिज्ञः स्मयमाण उवाचतम ब्राह्मणं कृष्ण भगवान् प्रगसन् प्रियं प्रेम्णः निरीक्षणेनैव लक्षण खलु सदां गतिः श्रीभगवान् उवाच किम् उपायनम् आनीतं ब्रह्मण्यः भवतः गृहात् अप्युपाहृतं भक्तिः प्रेम्णा भुर्येव मे भवेत् पूज्याप्यापक्तोपहृतं न मेः दोषाय कल्पते पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति अतः भक्तिपहृतम् अश्नामि प्रयतात्मनः यत्युक्तापि त्वजस्तस्मै वेदितः पतयः श्रियः पृथक्प्रसृतिं राजन् न प्रायच्छत् अवाङ्मुखः सर्वभूतात्मतृक् साक्षात् तस्यागमनकारणं यज्ञाय अचिन्तयन् नायं श्रीकामः मामपजत्तु पुरा पतिव्रतायास्तु सह प्रियचिकित्सया प्राप्तो मामस्य दास्यामि सम्बोधो अमत्य दुर्लभः इत्थं विचिन्त्य वासनात् चीरबत्तान् जन्मनः स्वयं जहार किमिदमिति पृथगदण्डलान् अन्वेदत्वोपनीतं मे परमप्रेरणं सगैः तत्पर्यन्त्याङ्गमां विश्वमेदे पृथगदण्डलाः यदि मुष्टिं सगुर्जक्त्वा यदि याम जक्तुमाददेः तावन् श्रीजगृहे हस्तं तत्परा परमेष्ठिनः यदावतालं यस्मात्मनः सर्वसम्पत्समृद्धये अस्मिन् लोके अथवामुष्मिन् पुंसस्तु दोषकारणं ब्राह्मणस्तं तु रजनीं उषित्वा अच्युतमन्दिरे भक्त्वा पीत्वा सुगं मेनः आत्मानं स्वर्गतं यदः स्वभूते यशोभावेनः स्वसुखेन अभिवन्तितः जगामस्मारकं ततः पत्यमनुवृज्य वन्तितः सचालत्वा जलं कृष्णान्नदु याचितवान् स्वयं स्वगृहाणं विडितो आगच्छन् महद्दर्शन निर्वृतः अहो ब्रह्मण्यते वास्य दृष्टा ब्रह्मण्यदामयः यत् दरिद्रतमो लक्ष्मीम् आश्रिष्टो विप्रदोरसि स्वाहं दरिद्रपापिज्ञानको कृष्णः सृष्टिनिकेतनः ब्रह्मवन्तरिति स्माहं बाहुभ्यं परपरिरम्बितः निवासित प्रियादृष्टिः पर्यङ्क प्रादो यदा महेशाविजितः शान्तः बालव्यजनहस्तयः शुश्रूषया परमया पादसम्भाषणादिभिः पूजितदेवदेवेन विप्रदेवेन देववत् स्वर्गाभवर्गयो पुंसां रासायमभुवि सम्पदां सर्वासमवेत्सिद्धीनां मूलं सच्चरणार्चनं
अधुना अयं धनं प्राप्तः पात्यन् उच्चैः न मां स्मरेत् इति कारुणिकं मनं धनं मे अवरि नाददात् इति तञ्चिन्तयन्नन्तः प्राप्तः निजगृहान्तिकं सूर्यानलेन्तु सङ्गाशे विमानैः सर्वतो वृतम् यशत्वभवनोद्यानैः भोजत्वजं कुलाकुलैः प्रोत्पल्लकुमुदाम्बोज प्रह्लादोत्पलवारिभिः यष्टं स्वलङ्कृतैः पुंभिः स्त्रीभिश्च हरिणाक्षिभिः किमिदं कस्य वस्त्राणं कथम तदिदं मिथ्यभूत् तदिदं मिथ्यभूत् एवमेमां समानं तं तरः राजा अमरप्रभाः हृद्यकृष्णन् महाबाहं वेदवाच्येन भूयसा पतिमाहतमाहन्यः पत्न्योत्तार्षिति सम्भ्रमा चक्रमा गृहात्वर्णं रूपिणी श्रीरिवालयमात् अद्यव्रता पतिं दृष्ट्वा प्रेमोत्कण्ठाश्रुलोचना मेलिदाक्ष्यनमत् बुद्ध्या मनसा परिशस्वजे अत्यभिक्ष विस्फुरन्तीं देवीं वैमानिकीं इवः दासीनां निष्कण्ठिनां मध्ये प्रान्तिं स विस्मितः प्रीतः स्वयं तया युक्तः प्रविष्टो निजमन्त्रं मणिस्तम्भ सदोपेदं महेन्द्रपवनं यथा अयप्यनडभः सय्या तान्तरुक्मपरिच्छदाः पर्यङ्क हेमदण्डानि चामरवचनानि च आसनानि च हैमणिः मृदुपस्तरणानि च मुक्तादामविलम्पिनि वेदनानि तुमन्ति च स्वच्छस्फटिकगुट्येषु महामार्गदेषु च रत्नदीपाप्राचमानललनारत्नसंयुतः विलोक्यः ब्राह्मणस्तत्र समृद्धिः सर्वसम्पदां तर्कयामास निर्व्यक्तः स्वसमृद्धि अहैतुकीं ऋणं वदेतन्मम दुर्भगस्य सरस्वतरित्रस्य समृद्धिहेतुः महाविभूतिरवलोकतो अन्यो नैवोपपद्येत यदुत्तमस्य अन्वप्रवाणः विशुद्धः समक्षं याचष्णवो आचष्णवे भूर्यवे भूरि भोजः पर्जन्यवर्तत स्वयं वीक्षमाणो दासास्कानां वृषभः सखा मे किञ्चित् करोत्युर्वपि यत् स्वदत्तम सुहृत्कृतम पल्पवि भूरिखारी मयोपनीतं हृदयैकमुष्टिं प्रत्यगृहीत प्रीतियुधो महात्मा अस्य मे सौहृद सख्यमैत्री दास्यं पुनर्जन्मनि स्यात् महानुभावेन गुणालयेन विशस्यतस्तत् पुरुषप्रसङ्गः भक्ताय चित्र भगवान् हि सम्पदो राजं विभूतिर्न समर्थयत्यजः अधिकबोधाय विचक्षण स्वयं पश्य निपादं तनिनां मदोद्भवम् एतं व्यवसितो बुद्ध्याः भक्तो अदीव जनार्दने विषयाञ्च जायाध्यक्षन् बुभुजे नादिलम्बडः तस्य विहिते पदे पश्य हरिरज्ञपदे प्रभुः ब्राह्मण प्रभुवो दैवं न देव्य विद्यते परम एवं स भगवत् सुहृत् तथा दृष्ट्वा स्ववृत्तिरजितं पराजितं तज्जाने वेगोदितात्मबन्धन तद्धामले अचरितः सतां गतिम् एतद् ब्रह्मण्यते वस्य श्रुत्वा ब्रह्मण्यतां नरः लब्धभावो भगवति कर्मबन्धात् विमुच्यते इति श्रीमद्भागवते महावर्णपाल्मसंहितायाम् अष्टमस्कन्धे उत्तरार्धे ऋतुगोपाख्यानं नाम अशीतितमो अध्यायः। श्री हरे नमः शरणं गोपिका जीवनस्मरण गोविंद गोविंद। जय जानिकांत स्मरण जय जय राम राम। जय இப்போ கொஞ்ச நேரம் ரிலாக்ஸ் பண்ணிட்டு அப்புறம் நம்ம பாராயணம் பண்ணலாம். கொஞ்சம் இடைவெளி விட்டு பாராயணம் பண்ணலாம். ராம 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 ராம. இப்போ இந்த குசல பாக்கியத்தோட இப்போ பூர்த்தி பண்ணிக்கலாம். அப்புறம் பாராயணம் பண்ணலாம். ராம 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 ராம. राम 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 राम। श्री रामनाथ संगीत की जय, श्रीमद् भागवत भवन की जय, साधु मंडली की जय, आंजनेय स्वामी की जय। राम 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 राम।